ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु चातुरर्थिकप्रकरणे भवामः। अस्माकं क्रमे अस्य चातुरर्थिकप्रकरणस्य गतपाठः चतुर्थः पाठः प्रवृत्तः। तस्मिन् चतुर्थे पाठे अस्माभिः तत्र वैञ्छणकठचिरसेनिर्ढञ्ञय भक्भिं कक्कठकोरिहणकृशाश्वर्षे कौमुदकाशतृणप्रेक्षाश्मसखिसङ्काशबलपक्षकरणसुगङ्गमप्रगदिनवराहकुमुदादिभ्यः इति सूत्रस्थः अवशिष्टः विचारः कृतः। तत्र सर्वे अपि गणाः ये सन्ति तेषु गणेषु ये शब्दाः पठिताः वर्तन्ते तेषां शब्दानां पाठः कृतः, अपि च तत्तद्गणस्य एकमेकम् उदाहरणं मुख्यतया अस्माभिः साधितम्। ततश्च अस्मिन्नेव गणे तत्र पथः पन्थ च इति गणस्थं सूत्रमपि पठितं। नाम एतत् सूत्रमध्ये एव एतत् सूत्रपठनानन्तरं तत्र अस्माभिः सूत्रं पठितं जनपदे लुप् इति। जनपदे वाच्य चातुरर्थिकस्य लुप् स्यात् इति तस्य अर्थः। अतः तद् पञ्चालानां निवासः जनपदः पञ्चालाः इति रूपं साध्यते। पञ्चालाः इत्यत्र तन्नाम तत्र चातुरर्थिकः यः प्रत्ययः कृतः अण् तस्य निवासः इत्यस्मिन् अर्थे तस्य श्रवणं न भवति, तस्य लोपः भवति। अतः पञ्चालानां निवासः जनपदः इति एतस्मिन् अर्थे तत्र इदं रूपं यदस्माभिः साधितं तत्र विशिष्टा काचित् व्यवस्था अन्या अपि अस्माभिः दृष्टा। सा अन्या विशिष्टा व्यवस्था का इति चेत् लुपि युक्तवद्व्यक्तिवचने इति। नाम लुपि सति व्यक्तिवचने युक्तवत् भवतः। युक्तशब्देन तत्र प्रकृतिः गृह्यते, व्यक्तिशब्देन तत्र लिङ्गं गृह्यते, वचनशब्देन तत्र संख्या गृह्यते। अतः विशेष्यानुसारं प्रकृते लुपि सति लिङ्गं वा वचनं वा न भवति, परन्तु यस्याः प्रकृतेः विशेष्यस्य विशेषणस्य साधनाय, विशेष्यस्य यद्विशेषणं किं पाञ्चालाः तस्य साधनाय तत्र तस्य लिङ्गं वचनं च तदेव स्वीक्रियते यत् प्रकृतेः मूलप्रकृतेः भवति। अर्थात् यस्याः प्रकृतेः तत्र विशेष्यार्थे प्रत्ययः कृतः भवति इति। तेन पञ्चालाः इत्यत्र जनपदः एकवचने यद्यपि विग्रहे श्रूयते तथापि पञ्चालाः इत्यत्र एकवचनं न भवति, परन्तु बहुवचनमेव भवति। यतोहि अत्र प्रकृतिः या स्वीकृता सा प्रकृतिः बहुवचनान्ता आसीत्। अतः एवं किल। ततः कुरवः, अङ्गाः, वङ्गाः, कलिङ्गाः इत्येतेषु सर्वेष्वपि उदाहरणेषु तत्र अस्माभिः तन्नाम बहुवचने नाम तत्र प्रयोगाः बहुवचनस्थाः एव दृष्टाः, यद्यपि बहुवचनस्थैः एतैः प्रयोगैः एकः जनपदः कश्चन बोध्यते। कुरवः अर्थात् कश्चन जनपदः, अङ्गाः अर्थात् कश्चन जनपदः, वङ्गाः अर्थात् कश्चन जनपदः, कलिङ्गाः अर्थात् कश्चन जनपदः। एवं रीत्या तत्र अस्माभिः उच्यते।
तत्र लिङ्गातिदेशस्य उदाहरणं व्याख्यात्रा कटुबदर्याः अदूरभवः जनपदः कटुबदरी इति उदाहृतम्। अतः तत्र जनपदे लुप् अपि च लुपियुक्तवद्व्यक्तिवचने इति या अन्या व्यवस्था, तस्याः व्यवस्थायाः विषये अस्माभिः अत्र पठितम्। समीचीनम्। एवञ्च एतावान् विषयः तत्र गते पाठे, चतुर्थे पाठे सम्पन्नः। अधुना तावत् वयम् अस्य चातुरर्थिकप्रकरणस्य अग्रिमं पाठम् आरभामहे। अयञ्च पञ्चमः पाठः भवति। एवं किल? तत्र पञ्चमे अस्मिन् पाठे अस्माभिः सूत्रम् अग्रे पठनीयं वर्तते, परन्तु तस्य सूत्रस्य आरम्भादपि पूर्वं व्याख्याता किञ्चित् कथयन् अस्ति। सः किं कथयन् अस्ति तद् अस्माभिः अवधेयं। किं कथयति पश्यन्तु। तदेतत् पूर्वाचार्यसूत्रं पाणिनिः प्रत्याचष्टे। तत्र गतपाठस्य अन्ते पङ्क्तिः आसीत् व्याख्यायाः, लिङ्गातिदेशे तु कटुबदर्याः अदूरभवः जनपदः कटुबदरी इति उदाहार्यं। नाम इदं तत्र उदाहरणं दातव्यं। कटुबदरी इति कटुबदरी इति जनपदः इत्यर्थः। अग्रे कथयति, तदेतत् पूर्वाचार्यसूत्रं पाणिनिः प्रत्याचष्टे। नाम लुपियुक्तवद्व्यक्तिवचनम् इति एषः नियमः प्राक्तनैः आचार्यैः, नाम पाणिनेः ये प्राक्तनाः आचार्याः व्याकरणस्य रचयितारः अभूवन्, तेषां व्याकरणेषु अयं विषयः दृश्यते। कः विषयः दृश्यते? नाम व्यक्तिवचने लुपि सति युक्तवत् भवतः इति। तैः कदाचित् एतत् सूत्रं साक्षात् एवमेव नोक्तं स्यात्। तेषां सूत्रं किञ्चित् भिन्नमपि भवितुम् अर्हति। आशयः तु अयमेव स्यात्, अथवा सूत्रद्वयेन अयं सर्वोऽपि विषयः उक्तः स्यात्। परन्तु सूत्रकारेण तु तेषाम् अभिप्रायः लुपियुक्तवद्व्यक्तिवचने इति सूत्रेण उपनिबद्धः। इदानीं लुपियुक्तवद्व्यक्तिवचने इति सूत्रं यद्यपि पाणिनिना रचितं सत्यं, परन्तु तस्मिन् सूत्रे यः विषयः उक्तः सः विषयस्तु पाणिनेः प्राक्तनैः आचार्यैः अभिप्रेतः वर्तते। नाम तैः सः विषयः उच्यते। पाणिनिना सः विषयः एकेन सूत्रेण अत्र उपस्थाप्यते। पश्चात् तस्य विषयस्य इदानीं प्रत्याख्यानं क्रियमाणं वर्तते। अर्थात् तस्य नियमस्य, कस्य नियमस्य? लुपियुक्तवद्व्यक्तिवचने इत्यस्य प्रत्याख्यानं क्रियते। तदेव व्याख्याता कथयति, तदेतत् पूर्वाचार्यसूत्रं पाणिनिः प्रत्याचष्टे। प्रत्याचष्टे अर्थात् प्रत्याख्यानं करोति। प्रत्याख्यानं नाम एकप्रकारकं खण्डनं तस्य उक्तस्य विषयस्य अनावश्यकता प्रतिपादनम् अथवा तस्य अन्यथात्वेन ग्रहणम् अन्यथात्वेन प्रतिपादनं वा। प्रकृते प्रत्याख्यानम् इत्यस्य तु अनावश्यकत्वप्रतिपादनम् एव। नाम तद् नास्ति यदि तर्हि अपि कार्यं सिद्ध्यति, तस्य अपेक्षा नास्ति इति उच्यते। एवं खलु? तर्हि प्रकृते यत् सूत्रं वयम् अधुना पठामः तेन इदम् उच्यते
यत् युक्तवद्व्यक्तिवचने इति न युज्यते, न कर्तव्यं, न क्रियते चेदपि क्लेशो नास्ति इति। अतः सूत्रं भवति तदशिष्यं संज्ञाप्रमाणत्वात् इति। सम्यक्। तत्र पदच्छेदः द्रष्टव्यः। सूत्रे प्रथमं पदं वर्तते तद् इति। प्रथमाविभक्तेः एकवचनान्तं वर्तते, नपुंसकलिङ्गे च तद् वर्तते। ततः परम् अशिष्यम् इति अस्ति। प्रथमाविभक्तेः एकवचनम् अस्ति। तदनन्तरम् असंज्ञाप्रमाणत्वात् इत्यत्र पञ्चमी विभक्तिः अस्ति। पञ्चमी विभक्तस्य प्रथमाविभक्तेः रूपं भवति संज्ञाप्रमाणत्वात् इति। प्रकृते विग्रहादिकं द्रष्टव्यं। तत्र शिष्यम् इत्यस्य कः अर्थः इति चेत् शासितुं शक्यं शिष्यं। शासितुं शक्यम् इत्यस्य कः अर्थः? यस्य अनुशासनं कर्तुं शक्यते। अनुशासनं नाम किं? नियमेषु उपनिबन्धनम् अथवा नियमेषु तस्य स्थापनम् इति। एवं खलु? तर्हि तत्र उच्यते यस्य शासनं कर्तुं शक्यते, यस्य नाम सूत्राणां माध्यमेन यद्विषयकाः नियमाः वक्तुं शक्यन्ते, व्युत्पादनं कर्तुं शक्यते इति, तत् शिष्यं भवति इति। अतः शासितुं शक्यं शिष्यम् इति तत्र उच्यते। न शिष्यम् अशिष्यं न एतत्पुरुषसमासो भवति। तदशिष्यं तत्र तद् इति पृथक् वचनम्, अशिष्यम् इति पृथक् वचनम्। अर्थात् अशिष्यम् इत्यस्य कः अर्थः तर्हि ज्ञातः? यत् शासितुं न शक्यं तद् अशिष्यं भवति इति। संज्ञाप्रमाणत्वात् इति। तदशिष्यं तत् अशिष्यम्, अशिष्यम् इत्यत्र नञ् तत्पुरुषसमासो भवति। यतः न शिष्यम् अशिष्यम् इति खलु उच्यते। अतः नञ् तत्पुरुषसमासः तत्र ज्ञेयः। समीचीनं। ततः अग्रे संज्ञायाः प्रमाणं संज्ञाप्रमाणं षष्ठी तत्पुरुषसमासो भवति। संज्ञाप्रमाणस्य भावः संज्ञाप्रमाणत्वम्। एवं खलु? तस्मात् संज्ञाप्रमाणत्वात् इति तत्र विग्रहः उच्यते। एवं तर्हि तदशिष्यं संज्ञाप्रमाणत्वात् एतस्मिन् सूत्रे यानि पदानि दृष्टानि तेषां पदानाम् अस्माभिः विभक्तिनिर्देशः विग्रहः च ज्ञातः। समीचीनं। प्रकृते किं किम् अनुवर्तते तद् द्रष्टव्यम्। एतत् सूत्रं प्रति कस्यचित् अनुवर्तनम् अस्ति वा न वा इति द्रष्टव्यमस्ति। यद्यपि अनुवर्तनम् अत्र साक्षात् इतः प्राक्तनसूत्रस्य नापेक्षितम्। इतः प्राक्तनं सूत्रं तत्र अष्टाध्याय्यां भवति। योग नाम एतत् विशेषणानां च जातेः यच्च कौमुद्याम् अग्रे पठिष्यते। ततः अपि पूर्वं लुपियुक्तवद्व्यक्तिवचनम् इति भवति। अतः तद् इत्यनेन युक्तवद्वचनम् अत्र ग्राह्यम्। तद् अग्रे अस्य उदाहरणसमये अथवा उदाहरणस्य चिन्तनं यदा करिष्यामः तदा विषयः स्पष्टः भविष्यति। एवं खलु? तर्हि व्याख्यायां यथा विषयः आरभ्यमाणः वर्तते ततः पूर्वम् अस्माभिः अस्य सूत्रार्थः द्रष्टव्यः। किमुच्यते? युक्तवद्वचनं न कर्तव्यं। नाम यद् युक्तवद्वचनं कृतं, केन कृतं? तत्र लुपियुक्तवद्व्यक्तिवचने इत्यनेन। तन्न कर्तव्यं। कुतः? संज्ञानां प्रमाणत्वात् इति। नाम संज्ञानां स्वयं प्रामाण्यं भवति। अतः तासां संज्ञानां प्रामाण्यमादाय
व्यक्तिवचनत्वस्य अपेक्षा एव नास्ति इति तत्र मूले सूत्रार्थः उच्यते। तत्र कारणं यद्यपि वक्ष्यते किं संज्ञानां प्रमाणत्वात् इति, एवं खलु। तर्हि संज्ञानां प्रमाणत्वम् इत्यनेन किं विवक्षितं तदपि अत्र चिन्तनीयं वर्तते। ततः पूर्वं व्याख्याता किं कथयन्नस्ति, कथञ्च प्रतिपादयन्नस्ति इति अस्माभिः श्रोतव्यम्। इति चेत् व्याख्यात्रा यदुच्यते तदपि द्रक्ष्यामः, परन्तु ततः पूर्वम् अस्य अभिप्रायः कः। नाम तदशिष्यं संज्ञा प्रमाणत्वात् सूत्रार्थः कृतः खलु, युक्तवद्वचनं न कर्तव्यम् इति, एवं किल। ततः तत्र अष्टाध्याय्याः सूत्रक्रमं यदि भवन्तः पश्यन्ति, लुपि युक्तवद्व्यक्तिवचने 51 सूत्रं, ततः परं विशेषणानां चाजातेः इति 52 सूत्रं, तदनन्तरं तत्र तदाशिष्यं संज्ञा प्रमाणत्वात् इति खलु उच्यते। तर्हि तच्छब्देन अत्र तद् युक्तवद्वचनम् इति उच्यते। नाम युक्तवद्वचनं कर्तुं न शक्यते, नाम तस्य शासनं न कर्तुं शक्यते। शासनं नाम तस्य अनुशासनं कर्तुं न शक्यते। युक्तवद्भावः यः उक्तः पूर्वं, तस्य पूर्णरूपेण विधानं कर्तुं न शक्यते, अनुशासनं कर्तुं न शक्यते, एवं किल। कुतः? यतः संज्ञाप्रमाणत्वात्, संज्ञानां प्रमाणत्वात् इत्युक्तं। संज्ञानां प्रमाणत्वम् अर्थात् कोऽर्थः? नाम इमाः संज्ञाः लोकप्रमाणेन सिद्धाः भवन्ति, अर्थात् लौकिकेन व्यवहारेण स्वतः एव सिद्धाः भवन्ति इति। एषः जनपदः पञ्चालाः इति उच्यते, एषः जनपदः कुरवः इत्युच्यते, अथवा अङ्गाः, वङ्गाः, कलिङ्गाः इत्युच्यते। तर्हि इमाः संज्ञाः लोकसिद्धाः वर्तन्ते, एवं किल। लोके एव तासां संज्ञानां प्रामाण्यं, लोकादेव प्रामाण्यं स्वीक्रियते। क्वचित् तथा नापि स्यात्, युक्तवद्वचनं तथा क्वचित् नापि स्यात्, क्वचित् भवत्यपि। अतः यत्र यत्र भवति ते ते प्रयोगाः लोकादेव ज्ञातव्याः। तेषां सर्वेषामपि प्रयोगाणां तत्र अनुशासनं कर्तुं न शक्यते, एवं किल। तत् अशिष्यम् अर्थात् शासितुम् अयोग्यं, शासयितुं न शक्यते, तेषाम् अनुशासनं कर्तुं न शक्यते इति उच्यते, एवं किल। तत्र व्याख्यातारम् अधुना पश्यन्तु। यथा दारा इत्यादौ, दाराः इति कश्चन शब्दः, सः शब्दः कः नाम कस्मिन् लिङ्गे भवति इति चेत् पुल्लिङ्गे भवति, किञ्च नित्यबहुवचनान्तः भवति सः शब्दः। दार इति शब्दः तत्र भवति, तस्य स्त्रीलिङ्गत्वेन एव क्षन्तव्यः, पुल्लिङ्गे एव व्यवहारः क्रियते, किञ्च बहुवचने एव व्यवहारः भवति तस्य। तदेव कथयति। यथा दाराः इत्यादौ शास्त्रीयपुंस्त्वविशिष्टस्य एव स्त्रीरूपार्थस्य भानम् इति। तत्र सः विद्यमानः यः शब्दः वर्तते, दारशब्दः, सः नित्यबहुवचनान्तः पुल्लिङ्गे च, परन्तु तेन अर्थः कस्य अवगम्यते? स्त्रियः अर्थः अवगम्यते वा पुरुषस्य अर्थः अवगम्यते वा इत्येतत् न, स्त्रियः एव अर्थः अवगम्यते। दाराः अर्थात् काचित् स्त्री या पत्नी भवति, मम पत्नी मम दाराः, अथवा सीता श्रीरामस्य दाराः, सीता इति एकवचने शब्दः, दाराः इति बहुवचने, एवं किल। तर्हि तादृशी व्यवस्था कुतः? लोकात्।
संस्कृतवाङ्मये तादृशी व्यवस्था लोकात् उद्ध्रियते। लोके तथा प्रयोगाः सन्ति, अतः ते प्रयोगाः यथावत् व्यवह्रियन्ते। तर्हि तेषाम् एवम् अनुशासनं न कर्तुं शक्यते यत् एषा स्त्री वर्तते, एषा काचित् एकसङ्ख्याका वर्तते, अतः तत्र दारशब्दः अपि स्त्रीलिङ्गे एव भवतु अथवा एकवचनस्थः एव भवतु न। कुतः? यथा लोके प्रयोगः तथा न श्रूयते। लोके दारशब्दः इति नित्यबहुवचनान्ते पुल्लिङ्गे च श्रूयते। एते मम दाराः, अर्थात् एषा मम पत्नी इति, अथवा अमुक नाम अमुकनाम्नी मम पत्नी वर्तते इति अर्थः तस्य दारा इति शब्दस्य स्वीक्रियते। तर्हि कथयति इत्यादौ नाम दाराः इत्यादौ शास्त्रीयपुंस्त्वविशिष्टस्य एव स्त्रीरूपार्थस्य भानं भवति। तथा नाम यथा लोके तथा लुपि सति शास्त्रीयप्रकृत्यर्थगतलिङ्गसङ्ख्याविशिष्टस्यैव स्वार्थस्य लोकव्यवहारादेव भानं सम्भवति। नाम यथा प्रकृते लुपि युक्तवद्व्यक्तिवचने इति खलु उक्तं पूर्वं। नाम लुपि सति प्रकृतेः यल्लिङ्गं, प्रकृतेः च यद्वचनं तदेव लिङ्गं तदेव च वचनं विशेषणस्यापि भवति। एवं खलु इति यत् शास्त्रेण उच्यमानं वर्तते। पश्यन्तु, तथा लुपि सति शास्त्रीयप्रकृत्यर्थगतलिङ्गसङ्ख्याविशिष्टस्य एव नाम लिङ्गसङ्ख्यासहितस्य एव कस्य विशेषणादिकस्य स्वार्थस्य लोकव्यवहारादेव भानं सम्भवति। नाम तल्लोके प्रयोगाः दृश्यन्ते श्रूयन्ते, तदनन्तरं शास्त्रे तेषाम् अन्वाख्यानं भवति इति, तद्लोकव्यवहारेणैव स्पष्टं भवति इति। लोकव्यवहारादेव तस्य भानम् अर्थात् ज्ञानं भवति। कथयति न तु तदंशे शास्त्रव्यापारापेक्षा इति भावः। नाम तादृशानां प्रयोगाणाम् अन्वाख्यानाय शास्त्रस्य व्यापारस्य अथवा शास्त्रस्य कर्तव्यस्य अपेक्षा नास्ति। सा व्यवस्था लोकादेव सङ्कलनीया। तद् शासितुं न शक्यते। तद् अशिष्यम् इत्युक्तं खलु। शासितुं योग्यं शिष्यम् इति भवति। अतः तत् शासितुं न शक्यते, तस्य अनुशासनं कर्तुं न शक्यते। कुतः? लोकव्यवहारादेव तत्र सिद्धिः जायते। एवं खलु। तत्र निदर्शनं दाराशब्दस्य दत्तं। किमर्थं? सर्वत्र अन्यत्र नियमः क्रियते अस्माकं व्याकरणशास्त्रे। किं नाम अयं शब्दः एकवचनः अस्ति, बहुवचनस्थः अस्ति अथवा द्विवचनस्थः वर्तते। अस्य विशेष्यस्य विशेषणशब्दः अपि तत्तद् लिङ्गे तत्तद् वचने एव भविष्यति इति उच्यते। दाराशब्दविषये तथा कुतो न उच्यते इति चेत् लोके व्यवहारं वयं पश्यामः। यथा लोके व्यवहारः अस्ति तथा शास्त्रे तस्य निवेशं कुर्मः। तदनुसारं शास्त्रे नियमाः भवन्ति। परन्तु प्रकृते तावत् नाम तत्र युक्तवद्भावः यः वर्तते, सः युक्तवद्भावः अपि लोकव्यवहारादेव सिद्धः भवति। तदर्थं शास्त्रस्य व्यापारः नाम शास्त्रं कर्तव्यम् अथवा तस्य अनुशासनं कर्तव्यम् इति आवश्यकं नास्ति इत्युच्यते। एवं खलु। तदशिष्यं संज्ञाप्रमाणत्वात् नाम संज्ञाव्यवहारः लोके तेषां व्यवहारः यः वर्तते, तेन व्यवहारेण एव तेषां लिङ्गवचनादिकं सर्वं स्पष्टं भवति। अथवा लौकिकव्यवहाराधीनः तादृशानां शब्दानां तत्र लिङ्गवचनादिविषयः भवति इति। तदेव तत्र मूले यदुक्तं नाम कुतः एषा व्यवस्था मूले तत्र उक्तं खलु संज्ञानां प्रमाणत्वात्। सः अर्थः कुतः उच्यते? संज्ञाप्रमाणत्वात् इति साक्षात् सूत्रे उक्तं। तस्य कथयति
अर्थं कथयति व्याख्याता। संज्ञानां प्रमाणं संज्ञानाम् इति कथयति लोकव्यवहाराणाम् इत्यर्थः इति। नाम ते प्रयोगाः लोकव्यवहारसिद्धाः वर्तन्ते इति। अतः तेषां यथा यथम् अथवा यथावत् अनुशासनं कर्तुं न शक्यते इति। अत्रैव तत्त्वबोधिनीकारः किं कथयति तत् पश्यन्तु। नाम तदशिष्यं संज्ञाप्रमाणत्वात् इत्यत्र कथयति पूर्वाचार्यानुरोधेन कृतं सूत्रं सम्प्रति व्याचष्टे, अर्थात् लुपियुक्तवद्व्यक्तिवचने इति प्राक्तनैः आचार्यैः एतत् सूत्रं यत् कृतं वर्तते, पाणिनिना तत् सूत्रं लिखितं सत्यं, परन्तु सा व्यवस्था पाणिनेः न, सा व्यवस्था प्राक्तनैः आचार्यैः उच्यते। तस्याः पाणिनिना प्रत्याख्यानम् अर्थात् खण्डनं क्रियमाणं वर्तते। केन? तदशिष्यम् इति कथयति। सरलतया तत्त्वबोधिनी इतोपि सरलतया कथयन् अस्ति। किं कथयति पश्यन्तु। पञ्चालाः अङ्गाः वङ्गाः कलिङ्गाः इत्यादयः जनपदस्य यथा यथं बहुवचनाद्यन्ताः एव संज्ञाः, न तु अत्र यत्नेन लिङ्गसङ्ख्ये प्रतिपादनीये इति। आपो दारा इत्यादिषु यथा, नाम अपशब्दः अस्ति, अप् जलार्थे अप् इति, सः नित्यबहुवचनान्तः स्त्रीलिङ्गे च। दाराः इत्यादिषु यथा, दारा इति शब्दः नित्यबहुवचनान्तः पुल्लिङ्गे च। न हि तत्र शास्त्रेण लिङ्गसङ्ख्ये प्रतिपाद्येते इति भावः। नाम आपः दारः इत्यादिषु प्रयोगेषु किमपि शास्त्रं नास्ति, येन शास्त्रेण तत्र लिङ्गव्यवस्था वा वचनव्यवस्था वा उच्यते इति। तत्र अपशब्दस्य स्त्रीलिङ्गं नित्यबहुवचनान्तं लोकादेव स्वीक्रियते। दाराशब्दस्य नित्यपुल्लिङ्गत्वं नित्यबहुवचनान्तं च लोकादेव स्वीक्रियते। अतः यथा अप् दाराः अथवा यथा आपः दाराः इत्यादीनां प्रयोगाणां लिङ्गवचनव्यवस्था साक्षात् शास्त्रेण न क्रियते, परन्तु लोकादेव सा व्यवस्था स्वीक्रियते। एवं तत्र युक्तवद्भावः अपि अस्माभिः लोकादेव ज्ञेयः। लोके यथा प्रयोगः व्यवह्रियमाणः वर्तते, तादृशः प्रयोगः ग्राह्यः, तस्य प्रयोगश्च कर्तव्यः इति। तद् कियद्वा शासितुं शक्यते, सा सर्वापि व्यवस्था शासितुं न शक्यते इति। अतः लोकाधीना लोकव्यवहाराधीना सा व्यवस्था लोकादेव ग्राह्या इति तत्र युक्तवद्भावविषये कथयन् अस्ति आचार्यः पाणिनिः। यद्यपि तत्र युक्तवद्भावः यः वर्तते सः आचार्येण पाणिनिना कुतः खण्ड्यमानः वर्तते, तर्हि सर्वेषामपि शब्दानां विषये एवं वक्तुं शक्येत खलु। नाम अन्ये ये शब्दाः वर्तन्ते, अयं शब्दः पुल्लिङ्गे, अयं शब्दः स्त्रीलिङ्गे, अयं नपुंसकलिङ्गे, एतत् क्रियापदम् एतद् इत्थं भवति, अयं वैदिकः प्रयोगः, अयं लौकिकः प्रयोगः। अतः सः सर्वोऽपि शब्दः लोकात् गृहीतुं शक्यते एव खलु, यतः आदौ प्रयोगः अस्ति एव। वैदिकात् वैदिकाः शब्दाः ज्ञाताः भविष्यन्ति, लोकात् लौकिकाः शब्दाः ज्ञाताः भविष्यन्ति। तर्हि यथा युक्तवद्भावविषये उच्यमानं वर्तते यत् तेषां संज्ञाप्रामाण्यं भवति, नाम लोके यथा व्यवहारः तेषां क्रियमाणः वर्तते तदेव प्रमाणीभूतः भवति इत्येतत्। तथा न सर्वेषां शब्दानां विषयेन सर्वेषां शब्दानाम् अन्वाख्यानम् अपेक्षितं। तस्य शब्दस्य अर्थः कः, तत्र प्रकृतिः का, तत्र कः धातुः, कस्मिन् अर्थे वर्तते, तस्मात् कः प्रत्ययः कस्मिन् अर्थे वर्तते इति सर्वं वक्तव्यस्य, इति सर्वस्यापि वक्तव्यस्य अपेक्षा अस्ति। परन्तु युक्तवद्भावव्यवस्था या वर्तते सा तु केषाञ्चन एव शब्दानां वर्तते, बहूनां शब्दानां तु न वर्तते इति कृत्वा तत्र लौकिकम् एव प्रामाण्यम् अस्माभिः ग्राह्यम्
अपि च अस्माकं व्याकरणस्य ये शुद्धनियमाः वर्तन्ते तैः नियमैः सह विरोधोऽपि भवति खलु। वयं तु वदामः नाम विशेष्यं यस्मिन् लिङ्गे यस्मिन् वचने भवति यस्यां विभक्तौ भवति, विशेषणमपि तल्लिङ्गे तद्वचने तस्यामेव विभक्तौ भवति, एवं खलु। तत्र विधानमपि अस्ति। एकवचन द्विवचन बहुवचनादि संज्ञाः, पुरुषसंज्ञाः, प्रथममध्यम उत्तमपुरुषसंज्ञाः, तैः सह कस्य कथं कथम् अन्वयः भवति इति स्पष्टतया ज्ञायते। परन्तु प्रकृते आगत्य तादृशं विधानं भग्नं भवति। विशेष्यमस्ति जनपदः एकवचने, परन्तु तस्य विशेषणं यदुच्यते अथवा निष्पाद्यमानम् अस्ति तद् बहुवचने। अतः शुद्धस्य शास्त्रीयस्य व्यवहारस्य तत्र किञ्चित् वैपरीत्यमपि दृश्यते। अतः तेषाम् अन्वाख्यानं कर्तव्यम् इत्यपेक्षया तान् वयं यथा लोके व्यवह्रियमाणाः सन्ति ते शब्दाः तान् तथैव स्वीकुर्याम इति तत्र उच्यते इति अभिप्रायः अस्ति आचार्यस्य पाणिनेः इति। इतः पूर्वं यद् सूत्रम् अष्टाध्याय्यां यद् सूत्रं वर्तते विशेषणानां जातेः तत् सूत्रं पश्चात् वक्ष्यते कौमुदीकारेण। सद्यः लुपियुक्तवद्व्यक्तिवचने एतदनन्तरं तत्र तदशिष्यं संज्ञाप्रमाणत्वात् इति सूत्रमेव साक्षात् कथयन् अस्ति। तत्र उभयोः सूत्रयोः साक्षात् सम्बन्धः इति कृत्वा उभयोः नाम तद् लुपियुक्तवद्व्यक्तिवचने इत्यस्य अपि च तदशिष्यं संज्ञाप्रमाणत्वात् इत्यस्य च। तर्हि एतावान् विषयः अस्मिन् सूत्रे भवति तदशिष्यं संज्ञाप्रमाणत्वात् इत्यत्र। यद्यपि तत्र तन्नाम किमित्युच्यते, इतः पूर्वं यत् सूत्रम् अष्टाध्याय्याम् उक्तं खलु, किम् अधुना विशेषणानां चाजातेः तदा जनपदे लुप् इत्यत्र एव वक्तव्यम् इति अग्रे वक्ष्यति। कः तत्र व्याख्याता कथयिष्यति। विशेषणानां चाजातेः इत्यत्र लुपियुक्तव्यक्तिवचने इत्यस्मात् उत्तरं पठितमिदं सूत्रं तत्रैव व्याख्यातुम् उचितम् इति अग्रे कथयिष्यति। तत् किमर्थं तत्रैव व्याख्यातुम् उचितं तत् तस्य सूत्रस्य अवगमनानन्तरम् अग्रे एव ज्ञास्यते सम्यक्। सद्यः दीक्षितः यं क्रमम् अष्टाध्याय्याः सूत्रस्य आश्रितवान् वर्तते तं क्रमम् आश्रित्य वयम् अग्रे पठामः। अस्तु, अग्रे अग्रिमसूत्रस्य तत्र आरम्भात् पूर्वम् अवतरणिकारूपेण कथयति व्याख्याता, एवञ्च लुबपि न विधेयः इत्याह। नाम युक्तवद्भावः यदि न कर्तव्यः इति यदि उच्यते केन तदशिष्यं संज्ञाप्रमाणत्वात् इत्यनेन, नाम सः युक्तवद्भावः अशिष्यं वर्तते अथवा युक्तवद्भावकरणम् अशिष्यं वर्तते, नाम शासितुं न शक्यते। कुतः यत् लोकव्यवहारादेव तत् सः सिद्धः भवति इति यदुक्तं, तर्हि इदं वचनं यदि उच्यमानं वर्तते तर्हि युक्तवद्भावः यस्यां स्थितौ भवति, कस्यां स्थितौ भवति, लुपि सति खलु भवति। लुपि युक्तवद्व्यक्तिवचने इति खलु अस्माभिः पठितं। नाम युक्तवद्भावार्थं लुप अपेक्षितः। लुप भवति अतः युक्तवद्भावः तत्र उच्यते तत्र लुपियुक्तवद्व्यक्तिवचने इत्यनेन। तर्हि लुपम् आश्रित्य एव अस्माभिः युक्तवद्भावः प्रतिपाद्यते।
तर्हि युक्तवद्भावः एव न कर्तव्यः यदि, तर्हि तस्य उपजीवकः अपि न स्यात्। उपजीव्यः कः अस्ति? युक्तवद्भावः। तं कः जीवयति? तस्य उपजीवकः कः? सः सः लुप्। अतः तत्र तदेव कथयति व्याख्याता, एवञ्च लुबपि न विधेयः, नाम लुबपि न कर्तव्यः इति। तत्र तत्त्वबोधिनीकारः कथयति, पश्यन्तु। उपजीवकं प्रत्याख्याय उपजीव्यं प्रत्याचष्टे इति। खलु? नाम उपजीवकस्य प्रत्याख्यानं कृत्वा इदानीम् उपजीव्यस्यापि प्रत्याख्यानं करोति इति। नाम तदेव सरलतया मया उक्तमेव, पुनः तत्र नाम युक्तवद्भावः येन कारणेन उत्पन्नः तस्यापि अपेक्षा नास्ति। नाम लुपि सति खलु तत्र युक्तवद्भावः उच्यते लुपि युक्तवद् व्यक्तिवचने। तर्हि तदेव यदि नापेक्षितं तर्हि लुपपि न कर्तव्यः इति। लुपः कारणात् अस्य युक्तवद्भावस्य उत्पत्तिः जायते अथवा सः उच्यते शास्त्रे। मया अर्थात् मया पाणिनिना न मत्तः प्राक्तनैः आचार्यैः यदुच्यते तद् न कर्तव्यम्, अपेक्षा नास्ति। लौकिकव्यवहारेण एव तत्र निर्वाहः कर्तव्यः इति। तत्र कथयति तर्हि सूत्रं, नाम एतद्वचनं वक्तुमेव, नाम लुबपि तर्हि न विधेयः, लुबपि न कर्तव्यः। जनपदे लुप् इत्यादीनि उच्यमानानि सन्ति खलु, तर्हि तदपि न कर्तव्यम्। एतदर्थं सूत्रम् अग्रे कथयति, लुब्योगाप्रख्यानात् इति। तर्हि अस्य सूत्रस्य पदच्छेदः द्रष्टव्यः। अत्र प्रथमं पदं भवति लुप्, प्रथमाविभक्तेः एकवचनान्तं तद्भवति। द्वितीयं पदं भवति योगाप्रख्यानात्। योगाप्रख्यानात् इत्यत्र पञ्चमीविभक्तेः एकवचनं भवति। न प्रख्यानं योगाप्रख्यानात् इति अस्ति। सम्यक् अवधानेन पदं पश्यामः। तत्र विग्रहः कथं? न प्रख्यानम् अप्रख्यानं। समीचीनं। नै तत्पुरुषसमासो भवति। योगस्य अप्रख्यानं योगाप्रख्यानं, तस्मात् योगाप्रख्यानात् इति। एवं किल? तत्र योगः नाम सूत्रम् अथवा अष्टाध्यायी अथवा अष्टाध्यायी सूत्रकारेण रचिता। अत्र सामान्येन योगः इत्यनेन सूत्रमिति अवगन्तव्यम्। तर्हि तत्र अप्रख्यानं नाम अप्रतीतिः। अप्रख्यानात् अप्रतीतत्वात् तद्वक्ष्यते। तत्र व्याख्यातारं पश्यन्तु। तत्र एतत् सूत्रं प्रति कस्य अनुवर्तनमागच्छति तद् कथयति व्याख्याता। अशिष्यम् इति अनुवृत्तं पुल्लिङ्गेन विपरिणतं लुबित्यनन्तरं सम्बध्यते इति। लुब्योगाप्रख्यानात् नाम लुप् अशिष्यः नाम शासितुं न शक्यः, अथवा सः लुबपि न कर्तव्यः, येन कारणेन युक्तवद्भावः वक्तुम् आपतितः भवति। सः लुबपि न कर्तव्यः। एवं खलु? कुतः? अप्रख्यानात्। अप्रख्यानात् इत्यस्य तु अग्रे अर्थः उच्येत कदाचित्। अतः नाम तदशिष्यं संज्ञाप्रमाणत्वात् इत्यस्मात् सूत्रात् अशिष्यम् इत्यस्य अत्र अनुवर्तनं भवति इति। अतः तत्र किमुक्तम्? अशिष्यम् इति नाम अनुवृत्तः पुल्लिङ्गेन विपरिणितं, तत्र अनुवृत्तम् इति कर्तव्यम्। अशिष्यम् इति अनुवृत्तं। मम पुस्तके कश्चन लेखनदोषः वर्तते, सः तत्र परिष्कार्यः अस्तु। नाम अस्य अनुवर्तनं भवति, तर्हि सूत्रार्थः इत्थं जायते, तदुक्तमेव। तदाह किमाह लुबपि न कर्तव्यः, मूले पश्यन्तु सूत्रार्थम्।
लुबपि न कर्तव्यः अवयवार्थस्य इह अप्रतीतेः इति। एवं खलु, नाम अवयवार्थस्य अप्रतीतेः अवयवार्थस्य इह अप्रतीतेः इति अर्थः कुतः आगतः इति चेत् योगाप्रख्यानात् इति पदादेव आगतः। तत्र कथयति योगः अवयवार्थः, एवं खलु। तस्य अप्रख्यानात् अर्थात् अप्रतीतेः इत्यर्थः। प्रकृते सूत्र इति अर्थः योगशब्दस्य न स्वीक्रियमाणः अस्ति। योगस्य नाम तत्र किमुक्तम् अवयवार्थः इति, अथवा सम्बन्धस्य, योगस्य अर्थात् सम्बन्धस्य अथवा अवयवार्थस्य इति। अवयवः यत्र उपस्थितः भवति तत्र तस्य अवयविना सह कश्चन सम्बन्धः अपि उपस्थितः एव भवति, एवं खलु। तत्र किं कथयति, योगः अवयवार्थः तस्य अप्रख्यानात् अर्थात् अप्रतीतेः इत्यर्थः, तदाह अवयवेति। उक्तं खलु। अवयवस्य अवयवार्थस्य इह अप्रतीतेः इति उच्यते। अस्य स्पष्टीकरणं कुर्वन् कथयति, न हि पञ्चालाङ्गवङ्गादिसम्बन्धित्वेन पञ्चालाः अङ्गाः वङ्गाः इत्यादितः बोधः, अतः प्रत्ययः एव तत्र नास्ति इति भावः इति। अवगम्यते किल। नाम पञ्चालशब्दः अस्ति, अङ्गशब्दः अस्ति, वङ्गशब्दः अस्ति इत्यादिसम्बन्धत्वेन एव पञ्चालाः वङ्गाः अङ्गाः पञ्चालाः अङ्गाः वङ्गाः इत्यादि बोधः भवति इति नास्ति। नाम तत्र अभिप्रायः एषः, पञ्चालानां निवासः जनपदः पञ्चालाः इति बोधो न जायते, सर्वथा इति बोधः न जायते। पञ्चालाः यस्मिन् देशे यदि तत्र न सन्ति चेदपि सः देशः पञ्चालाः इति भवितुम् अर्हति, एवं खलु। एवमेव अङ्गाः तस्मिन् देशे यदि न सन्ति चेदपि सः जनपदः अङ्गाः भवितुम् अर्हति। वङ्गाः यदि तस्मिन् देशे न सन्ति तर्हि चेदपि सः देशः वङ्गाः इति भवितुम् अर्हति। नाम पञ्चालाः तत्र स्युरेव, अथवा अङ्गाः वा वङ्गाः वा तत्तद् जनपदे स्युरेव, अतः एव सः पञ्चालाः अथवा वङ्गाः अथवा अङ्गाः इति अस्ति इति आवश्यकं नास्ति। तदेव उक्तवान्, पञ्चालाङ्गवङ्गादिसम्बन्धित्वेन न हि इत्यतः वाक्यस्य आरम्भः कृतः। न हि पञ्चालाङ्गवङ्गादिसम्बन्धित्वेन पञ्चालाः अङ्गाः वङ्गाः इत्यादि बोधः। तत्र मूलतः पञ्चालाः अङ्गाः वङ्गाः वा जनाः स्युरेव, अतः एव सः जनपदः पञ्चालाः अङ्गाः वङ्गाः इत्युच्यते इति नास्ति। कस्मिंश्चित् काले तत्र ते पञ्चालाः अङ्गाः वङ्गाः न सन्ति चेदपि तस्य जनपदस्य पञ्चालाः अङ्गाः वा वङ्गाः तस्य जनपदस्य पञ्चालाः अङ्गाः वङ्गाः वा इत्यादि व्यवहारः भवत्येव, एवं खलु। इदानीं यथा कस्यचित् जनपदस्य नाम गोरक्षपुरः अथवा गोरक्षपुरम् इति अस्ति इति चिन्तयन्तु। तत्र सर्वेपि गोरक्षकाः भवन्ति इति अस्ति वा? न खलु। कदाचित् तत्र एकोपि गोरक्षकः न स्यात्, गोभक्षकाः एव सर्वे स्युः, तथापि तस्य नाम गोरक्षपुरम् इति वर्तते। अतः तत्र नाम तादृशस्य लुपः अपि अपेक्षा नास्ति तत्र, एवं किल। यतोहि अस्माभिः लुप् केन कृतः? जनपदे लुप् इत्यनेन खलु। तर्हि जनपदे लुप् इत्यनेन किम् उच्यते? कः अर्थः? जनपदे वाच्य चातुरर्थिकस्य लुप् स्यात् इति खलु उच्यते। तर्हि चत्वारः अर्थाः के? तदस्ति इति देशे तन्नाम्नि, तस्य निवासः अदूरभवश्च, तेन निवृत्तं तस्य निवासः अदूरभवश्च, एते सर्वेपि अर्थाः तत्र सङ्गताः भवेयुः इत्यपि नावश्यकम्।
एते चत्वारः अपि अर्थाः तत्र अन्तर्भवन्त्येव इति नास्ति, नावश्यकं। तदस्मिन् अस्ति ते देशे तन्नाम्नि, कदाचित् एतस्य अन्तर्भावः तत्र न भवितुं न स्यात्, तेन निवृत्तम् इति न स्यात्, तेन तस्य निवासः अथवा अदूरभवश्च। एषु यः कोऽपि अर्थः तत्र सङ्गतः न जायमानः स्यात्, तथापि तस्य जनपदस्य नाम पञ्चालाः अथवा अङ्गाः अथवा वङ्गाः, एवं खलु। तर्हि तदेव नाम सम्बन्धस्य तत्र अप्रतीतिः भवति। योगः नाम सम्बन्धः। मूले पश्यतु, योगः किमुक्तम्? अप्रख्यानात्, योगाप्रख्यानात् नाम योगस्य अप्रख्यानात्। योगः नाम सम्बन्धः अथवा अवयवार्थः इति यदुक्तं खलु, तस्य अप्रख्यानात् नाम तस्य अप्रतीतेः। प्रख्यानं नाम प्रतीतिः, तस्य अप्रतीतिः नाम सर्वथा अपि तत्र सम्बन्धस्य कस्यचित् प्रतीतिः भविष्यति इति नास्ति। सम्बन्धः नास्ति चेत् अपि तस्य जनपदस्य नामविशेषः सम्पन्नः भवति, दृश्यते लोके तथा, एवं खलु। एवं तत्र उच्यते। अतः लुब् विधानं न कर्तव्यम्। तत्र प्रथमवृत्तिकारः कथयति, पश्यन्तु। योगस्य अर्थात् सम्बन्धस्य अप्रख्यानात् अर्थात् अप्रतीतत्वात्। शृण्वन्तु भवन्तः। योगादेव वर्णाः इति व्यवह्रियन्ते, तत्राशक्यं लुब् विधानम्। अनन्तरसूत्रमपि इदमेव सूत्रं दृढीकरोति। अस्तु, नाम अनन्तरं यत् सूत्रम् आगच्छति तस्य दृढीकरणमपि एतेन एव उच्यते। तेनापि अयमेव विषयः उच्यमानः वर्तते। तदेव सूत्रेण विद्यमानेन एतेन पदेन यदुक्तं तत्रैव अस्माभिः मुख्येन अवधानं कर्तव्यं। योगस्य अप्रख्यानात्, योगस्य अप्रतीतेः। नाम पञ्चालाः एव सन्ति अस्मिन् प्रान्ते इति एतादृशः सम्बन्धः कदाचित् नापि भवति, तथापि सः जनपदः पञ्चालाः इत्युच्यते। तर्हि पञ्चालाः एव यदि तत्र न सन्ति तर्हि तत्र तदर्थकः प्रत्ययः अपि न स्यात्। प्रत्ययः यदि नास्ति तर्हि तस्य लुब् अपि न स्यात्। लुब् यदि नास्ति तर्हि तत्र युक्तवद्व्यक्तिभावस्य नाम युक्तवद्भावस्य तत्र अपेक्षा एव नास्ति। अतः तत्र लुब् अपि प्रकृते न कर्तव्यः। सर्वोऽपि अयं व्यवहारः लोकादेव ग्राह्यः। कस्यचित् जनपदस्य नाम जनपदा तत् पञ्चालाः इति वा, अथवा तत्र कुरवः अङ्गाः वङ्गाः इति वा व्यवह्रियमाणं वर्तते, तर्हि तल्लोकात् ग्राह्यं नास्ति। तत्र अन्वाख्यानस्य अथवा शासनस्य अथवा अनुशासनस्य, शब्दानुशासनस्य तादृशसन्दर्भे अपेक्षा नास्ति। लोकादेव निर्वाहः कार्यः इत्युच्यते। एवं खलु। तर्हि अग्रिमं यत् सूत्रम् इदानीं पठ्यमानं वर्तते तेनापि अयमेव तत्र विषयः दृढीक्रियमाणः वर्तते। तत्र व्याख्याता कथयति, इतः पूर्वं व्याख्यातुः भावः स्पष्टः खलु। किमुक्तं? न हि पञ्चालवङ्गादिसम्बन्धानां सम्बन्धित्वेन पञ्चालः अङ्गाः वा इत्यादयः बोधः इत्यादितः बोधः, अतः प्रत्ययः एव तत्र नास्ति इति भावः। अस्तु, अग्रे किं कथयति? प्रत्यय स्वीकारे बाधकमाह, नाम प्रत्ययः न स्वीकर्तव्यः। नाम तत्र प्रत्ययः एव नास्ति। प्रत्ययः कः? यस्य लुप् क्रियते, एवं खलु। सः नाम प्रत्ययस्य अभावः कुतः उच्यते? कुतः? यतः चत्वारः अर्थाः ये प्रकरणे अत्र उक्ताः ते कदाचित् तत्र नापि अन्तर्भवन्ति। तेषां चतुर्णाम् अर्थानाम् अभावे अपि कदाचित् पञ्चालाः वङ्गाः अङ्गाः इति प्रयुज्यन्ते। तर्हि ते अर्थाः तत्र यदि न दृश्यन्ते लोके कदाचित्, तर्हि
तस्मिन् अर्थे विद्यमानः प्रत्ययः अपि न भवति। सः प्रत्ययः नास्ति तर्हि तस्य लुब् अपि कुतः? लुब् यदि नास्ति तर्हि युक्तवद्भावोऽपि न वक्तव्यः। अतः कृत्वा एतत् सर्वमपि लोके यथा व्यवह्रियते तथा लोकादेव ग्राह्यम् इति। समीचीनं। तदेव अग्रे व्याख्याता कथयति प्रत्ययस्वीकारे बाधकमाह। नाम प्रत्ययः न भवति इति यत् पूर्वम् उक्तं, नाम तत्र सम्बन्धस्य अप्रतीतेः, तर्हि तत्र प्रत्ययः न स्वीकर्तव्यः इत्यत्र बाधकं किं? तद् बाधकं कथयति किम्? अग्रिमं सूत्रं तत्र तद् भवति किम्? योगप्रमाणे च तदभावे दर्शनं स्यात् इति अस्ति। तत्र उच्यते योगप्रमाणे इति प्रथमं पदं वर्तते, सप्तमी विभक्तेः एकवचनान्तं भवति, च इति अव्ययपदं भवति, तदनन्तरम् अग्रिमं पदं भवति तदभावे, सप्तमी विभक्तेः एकवचनं भवति, अदर्शनं प्रथमाविभक्तेः एकवचनं भवति, स्यात् इति क्रियापदं भवति। अस् धातोः लिङ्लकारस्य क्रियापदं स्यात् इति भवति। कथं विग्रहः? योगस्य प्रमाणं योगप्रमाणम्। तस्मिन् योगप्रमाणे षष्ठी तत्पुरुषः भवति। न भावः अभावः नै तत्पुरुषः भवति। तस्य अभावः तदभावः, तस्य अभावः तदभावः, तस्मिन् तदभावे अत्रापि षष्ठी तत्पुरुषः भवति। न दर्शनम् अदर्शनं नै तत्पुरुषः भवति। एतत् सूत्रं प्रति अपि अशिष्यम् इति अनुवर्तते। सम्यक्। एवं किल? अतः तत्र व्याख्याता कथं सूत्रार्थं प्रति अस्मान् नयन् अस्ति तत् पश्यन्तु। पञ्चाल अङ्गभङ्गादिशब्देषु योगस्य अर्थात् अवयवार्थस्य, योगः अवयवार्थः इति उक्तः खलु, अथवा सम्बन्धविशेषः। कयोः सम्बन्धः? नाम तत्र जनपदस्य यन्नाम वर्तते तस्य जनपदस्य नाम, तत्र तादृशाः जनाः वर्तन्ते, अतः तस्य नाम तद्देशे तदस्मिन् अस्ति इति देशे तन्नाम्नि इति ये अर्थाः उक्ताः तद् अर्थगतः सम्बन्धः। अतः उच्यते पञ्चालाङ्गभङ्गादिदेशेषु वङ्गादिशब्देषु योगस्य अर्थात् अवयवार्थस्य प्रमापकत्वे सति तदभावे पञ्चाल अंगादि क्षत्रिय संबंधाभावे संप्रति शूद्रादि राजके जनपदे पंचालादि शब्दो न प्रयुज्यते च यतः अतः पंचालादि शब्दाः जनपद विशेषेषु केवलरूढाः इति युक्तम् इत्यर्थः। अत्र एतां व्याख्यां पश्चात् द्रक्ष्यामः। सद्यः अहं योगप्रमाणे च तदभावे दर्शनं स्यात् इत्यस्य अर्थः इतोपि सरलतया मया उच्यते, तम् अर्थं पश्यन्तु। तत्र योगप्रमाणे च तदभावे दर्शनं स्यात् इत्यत्र अशिष्यम् इति अनुवर्तते इत्युक्तं खलु। तस्य सूत्रार्थं सरलतया अवगच्छन्तु। यदि पञ्चालादिशब्दाः सन्ति खलु, निवासाद्यर्थस्य वाचकाः स्युः। निवासादयः अर्थाः के? तस्य निवासः, अदूरभवश्च इत्यादयः ये चत्वारः अर्थाः उक्ताः, तेषु यः युक्तियुक्तः अर्थः यदि स्वीकर्तव्यः, तस्य यदि वाचकाः स्युः के पञ्चालादिशब्दाः, तदा निवासादिसम्बन्धाभावे, निवासादीनां यदा तस्य निवासः इत्यादि अर्थाः उक्ताः वर्तन्ते, तेषां यदा सम्बन्धस्य अभावः भवति तदा सम्बन्धाभावे
पञ्चालादीनाम् अदर्शनम् अर्थात् पञ्चालादिदयः ये शब्दाः वर्तन्ते तेषाम् अदर्शनम् अर्थात् अप्रयोगः स्यात्। एवं खलु? न चैवं भवति, तथा तु न भवति। ते शब्दाः तथैव प्रयुज्यन्ते। तेन ज्ञायते नैते योगनिमित्तकाः, अर्थात् एते शब्दाः योगनिमित्तकाः न भवन्ति इति। नाम योगनिमित्तकाः नाम सम्बन्धनिमित्तकाः एते शब्दाः न भवन्ति इति। परं संज्ञाः एताः देशविशेषस्य, एवं खलु? नाम इमाः देशविशेषस्य संज्ञाः वर्तन्ते। एषः अर्थः मया प्रथमावृत्तिग्रन्थात् सरलतया भवतां पुरतः उपस्थापितः। इदानीम् अत्र इतोपि अहं विवेचनं करोमि, ततः परं वयम् अत्र आगच्छामः। नाम भोः, तत्र योगः नाम सम्बन्धः इत्युक्तं। नाम पञ्चालाः इत्यादयः ये शब्दाः वर्तन्ते, एवं खलु? तत्र तस्य निवासः नाम ते निवसन्ति, नाम तत्र पञ्चालाः निवसन्ति, अतः अयं जनपदः पञ्चालाः इत्युच्यते। इति किं सर्वथा भवति वा? न। अथवा पञ्चालाख्याः क्षत्रियाः तत्र राज्यं कुर्वन्ति, तेषां निवासः वर्तते, अतः अयं जनपदः पञ्चालाः इति सर्वदा भवति वा? न खलु? कदाचित् तत्र इदानीं क्षत्रियाणां निवासः नास्ति तस्मिन् जनपदे, शूद्राः एव सन्ति सर्वेपि, क्षत्रियाः ततः निर्गताः अथवा अन्यत्र गताः इति चिन्तयन्तु। यथा कालः समानः न भवति खलु? सर्वदा तत्र क्षत्रियाः एव स्युः इति नास्ति, तत्र शूद्राः अपि भवन्ति। तर्हि पञ्चालाख्याः ये क्षत्रियाः आसन् ते तु तत्र अधुना न सन्ति। तर्हि अधुना ते तत्र न सन्ति, तर्हि अपि तस्य नाम किम्? पञ्चालाः इति न भवति वा? न खलु, तथा न भवति। पञ्चालाः इत्येव तस्य जनपदस्य नाम भवति। तर्हि अवयवार्थः कुत्र गतः? योगः तु तत्र न भवति। तर्हि सम्बन्धः एव यदि नास्ति तत्र, तर्हि तस्य निवासः इत्यादिषु अर्थेषु तत्र प्रत्ययः अपि न स्यात् खलु? ये चत्वारः अर्थाः परिगणिताः, ते चत्वारः अर्थाः एव तत्र यदि न सङ्गच्छन्ते अथवा सङ्गच्छेरन्, तर्हि तेषाम् अर्थानाम् अभावे अपेक्षितः प्रत्ययः अपि तत्र न स्यात्। तर्हि सः प्रत्ययः एव यदि न स्यात्, तर्हि तस्य लुपपि कुतः? लुबेव यदि नास्ति तर्हि युक्तवद्भावोऽपि कुतः? अतः सर्वम् इदम् आरब्धं प्रपञ्चनं नापेक्षितं। यथा लोके इमाः संज्ञाः व्यवह्रियमाणाः वर्तन्ते, ताः तथैव स्वीकार्याः। नाम गतसूत्रस्य एव विषयविस्तारः प्रकृते वर्तते। सम्यक्। तदेव व्याख्याता अवतरणिकायां कथयन्नस्ति। पश्यन्तु इदानीं किं कथयति? आम्, पञ्चालाङ्गवङ्गादिशब्देषु योगस्य अर्थात् अवयवार्थस्य नाम तस्य निवासः इत्यादि अवयवार्थस्य प्रमापकत्वे सति, नाम प्रमापकत्वं तत्र एकं प्रमापकत्वम्, एकः परिमाणः अथवा एकः नियमः तत्र क्रियते खलु? तेषाम् अत्र निवासः, अतः अयं जनपदः पाञ्चालाः इति पञ्चालाः इति उच्यते खलु? तर्हि कथयति प्रमापकत्वे सति तदभावे, एवं खलु? नाम अवयवार्थस्य अभावे, तदेव कथयति पञ्चालाङ्गादिक्षत्रियसम्बन्धाभावे। नाम ते पञ्चालाः आङ्गाः वङ्गाः च ये क्षत्रियाः सन्ति, तेषां सम्बन्धाभावे ते यदि तत्र न सन्ति चेदपि सम्प्रति शूद्रादिराजके जनपदे, इदानीं तस्मिन् जनपदे शूद्राः राज्यं कुर्वन्तः सन्ति अथवा ते सन्ति तत्र, पञ्चालादिशब्दो न प्रयुज्यते। नाम कदाचित् पञ्चालाः इति व्यवहारः तत्र न क्रियते, कदाचित् प्रयुज्यते च। यतः प्रयुज्यते इति न उक्तं, न प्रयुज्येत। नाम ते यदि शूद्रादयः, नाम तत्र पञ्चालाः मूलपुरुषाः ततः निर्गताः, ते न सन्ति, परन्तु तत्र इदानीं शूद्रादयः सन्ति राजत्वेन। तर्हि तु पञ्चालशब्दः तस्य जनपदस्य, पञ्चालाः इति शब्दः तस्य जनपदस्य कृते न प्रयुज्येत खलु इति तत्र आपत्तिः आदौ प्रकट्यते। तदनन्तरम् उच्यते प्रयुज्येत च यतः, परन्तु तत् प्रयुज्यते खलु।
तत्र पञ्चालः मूलपुरुषाः क्षत्रियाः न सन्ति, तेषां निवासः नास्ति चेदपि सत्सु शूद्रेषु अपि तत्र पञ्चालः इत्येव तस्य जनपदस्य व्यवहारः खलु क्रियते। अतः पञ्चालादिशब्दाः जनपदविशेषेषु केवलरूढाः इति युक्तम् इत्यर्थः। अतः एते केवलरूढाः एव भवन्ति इत्येव वक्तुं तत्र युज्यते। नाम अत्र न प्रत्ययः विधेयः न च लुग्विधेयः न च युक्तवद् भावः कर्तव्यः। एषा व्यवस्था लोकादेव ज्ञेया इति उच्यते। सम्यक् इति कश्चन सरलतायै स्पष्टतार्थं मया प्रयासः अत्र कृतः। अग्रिमपाठे वयम् अस्य योगप्रमाणे च तदभावे दर्शनं स्यात् इत्यस्य सूत्रार्थः यः कौमुदीकारेण उक्तः तद्दृष्ट्वा पुनः एतं विषयं सकृत् संस्मृत्य अग्रे गमिष्यामः। अद्यतनपाठस्य तावत् अत्रैव उपसंहरणं क्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च सैद्धान्तिकः विषयः एषः पठ्यमानः अस्ति अस्माभिः, अतः अत्र सूक्ष्मतया अस्माभिः अवगमनाय बुद्धिः कर्तव्या। भवतु नाम। एवञ्च तद्धितेषु चातुरर्थिकप्रकरणस्यास्य पञ्चमः एषः पाठः तत्र सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।